तत्र शरीरांतर्यामिनं जीवात्मानं तत्र भाति द्योदेति स शब्दः। एवं यस्मिन् प्रकरणे अहम् सूर्योभवम् अनुरोभम् इत्यादि प्रकरणेषु सर्वलोकसृष्टित्वं सर्वांतर्यामित्वं सर्वव्याप्तित्वं इत्यादि गुणाः परब्रह्मणि एव उपपद्यन्ते इत्यतः तस्मिन् प्रकरणे अहम् शब्दवाच्यः पुरुषोत्तमः जीवस्य अन्तर्यामी एव। एवं केषुचित् प्रकरणेषु केषुचित् प्रकरणेषु देहं केषुचित् प्रकरणेषु देहिनं केषुचित् प्रकरणेषु सर्वदेहिनं सर्वशरीरिणं सर्वव्यापकं भगवन्तं तत्र प्राप्नुवन्ति इमे शब्दाः। अत एव अद्वैतविषये वयमपि अद्वैतभावम् अङ्गीकुर्मः यथा द्वैतिनः अङ्गीकुर्वन्ति, परन्तु तत्र प्रकरणावसरः अस्माभिः मन्तव्यः। कुत्र तत् प्रयुज्यते, केन भावेन अङ्गीक्रियते इति तत्र विज्ञेयः अस्माभिः। अत एव तस्मिन् प्रकरणे अद्वैतशब्द चेतनाचेतनविशिष्टस्य ब्रह्मणः अद्वैतम् इति विशिष्टाद्वैतशब्दस्य व्युत्पत्तिः विशिष्टाद्वैतसम्प्रदाये। अद्वैतं तु अङ्गीक्रियते, परन्तु तत् न तु निर्विशेषचिन्मात्र स्वेतरसमस्तवस्तु शून्यब्रह्मणः अद्वैतम्। सजातीय विजातीय स्वगतभेदसहित चेतनाचेतनविशिष्टपुरुषोत्तमस्य ब्रह्मणः अद्वैतमिति। ब्रह्मशब्देन च स्वभावतो निरस्तनिखिलदोषः अनवधिकादिशी असङ्ख्येयकल्याणगुणगणः पुरुषोत्तमो अभिधीयते इति श्रीभाष्ये। एवम् अद्वैतशब्दे तत्र बहवः तत्र मोहिताः सन्ति। अद्वैतश्चेत् तत्र एवम् अद्वैतसिद्धान्ते एव अस्माकं सम्प्रदाये अद्वैतभावः अङ्गीक्रियते, परन्तु अद्वैतमते या अङ्गीकृतः सम्प्रदायः निर्विशेषचिन्मात्रब्रह्मवाद जगन्मिथ्यात्ववाद एवं तत्त्वमसि अयमात्मा अहं ब्रह्मास्मि अयमात्मा ब्रह्म प्रज्ञानं ब्रह्म इति महावाक्यानां अनुसंधान एवं अनुष्ठान चिंतनात्मक प्रक्रियया मुक्तिं प्राप्तुं शक्नोमि इति भावः तत्र अन्येभ्यः अन्यैः मतस्थापकैः बहुवारं खण्डितोऽस्ति। एवम् अद्वैत इति अद्वैतसम्प्रदाये यः विषयः प्रतिपादितः तस्य विषयस्य या दृष्टिः शङ्कराचार्य तत् प्रागपि औडुलोमि इति केषाञ्चन आचार्याणां मतं व्यासार्यैः उदाह्रियते ब्रह्मसूत्रे। एवम् औडुलोमि गोविन्दभगवत्पादः एवं माण्डुक्योपनिषत् कारिकां प्रारभ्य अद्वैतमतम् इति तेषां मते यः भावः यो अर्थः अद्वैतविषये अङ्गीकृतः सा अर्थ एव निराकृतः अन्यैः, न तु अद्वैतस्य समग्र अद्वैतस्य भावस्य खण्डनं। अद्वैतभावः अद्वैतार्थः अङ्गीक्रियते सर्वत्र, परन्तु येन भावेन शङ्कराचार्यप्रभृतिभिः मायावादिभिः कथितः सा विषयः सा भाव एव अस्माभिः दूरीकृतः। अत एव अधुना अस्मिन् एकस्मिन् दिने अस्मिन्नेव सम्मेलने वेदान्तविषये केचन तु तत्र प्रविभिक्षूणां कृते एवं प्रविष्ठानां कृते बालकानां कृते पण्डितानां कृते इति तत्र बहुधा विद्धा जनाः सन्ति। सर्वेषां कृते एकस्मिन् दिने एव येषां संस्कृतभाषायां परिचयोपि नास्ति तादृशानां तु बधिरमूकसंवादवत् एव भवति एतादृशाः प्रसङ्गालयः। संस्कृतभाषाविषये पण्डितापि ते भवेयुः येषां वेदान्तपारिभाषिक वेदान्तव्यवहारविषये परिचयो नास्ति तादृशामपि सुखसंवादवत् एव। ये किमपि ज्ञातुं न इच्छन्ति तादृशानां विषये अयं घोषः समुद्रघोषवत्। अत एव आङ्ग्लभाषायां विलिख्य वारं वारं यदि अनुवर्तते चेत् एतादृशाः प्रसङ्गाः, अधुना तु तत्र कन्यावस्थायां विद्यते वाक्यार्थसभा, अधुना तु वधू भवेत् सुमङ्गली भवेत् पतिव्रता सुचरित्रा भवेत् अनन्तरं तु फलदायिनी पयस्वती घृतमती मधुमती भवेत् तदनन्तरं,
अधुना तु अस्माभिः कश्चन विषयः प्रतिपादिश्चेत् तदेव तत्र अस्माभिः यदि अनुवर्तते क्रमशः किमर्थम् एवम् एवम् अनुवर्तते चेत् सर्वे फलसमन्विताः भवेयुः एवं केनचन पृष्टं मया तत्त्वज्ञानेन किम् अस्माभिः प्राप्यते गुरुसेवा क्रियते भगवत्सेवा क्रियते त्रिकोणगतिरिति तस्य नाम भक्तिः गुरुः एवं तत्त्वज्ञानम् इति त्रिकोणगतिरस्ति सद्गुरोप्राप्तिः एवं तत्त्वज्ञानसम्पत्तिः भक्तिप्राप्तिश्च ईश्वरस्य निर्व्याज कटाक्षबलेन वा सौहार्दबलेन वा भवति यदि ईश्वरस्य लवलेशसौहार्दम् अस्मासु विद्यते फलिष्यति चेत् तदनन्तरं सद्गुरोः प्राप्तिर्भविष्यति सद्गुरोः प्राप्त्यनन्तरं तत्त्वज्ञानं भवति तत्त्वज्ञानप्राप्त्यनन्तरं निष्प्रत्यूहतया निःसंशयात्मकभक्ति निरवधिकी भक्ति अस्माभिः कर्तुं शक्यते इति काचन गतिः येषु तत्त्वज्ञानपिपासा विद्यते सा पिपासा सद्गुरुं प्रापयिष्यति येषु तत्र दाहो विद्यते तापो विद्यते सद्गुरुः अस्माभिः सेवितव्यः तद्विज्ञानार्थं सगुरुमेवाभिगच्छेत् इति श्रुतिः एवं तत्त्वज्ञानस्य रुचिः ईश्वरस्य सौहार्दात् येषु तत्र भाति तादृशाः सद्गुरुं प्राप्नुवन्ति झटिति सद्गुरुप्राप्त्यनन्तरं तत्त्वज्ञाने ते परिमिलिताः भवेयुः अनन्तरं येषु भक्ति विद्यते ते सद्गुरुं प्राप्नुवन्ति सद्गुरुद्वारा तत्त्वज्ञानं प्राप्नुवन्ति च इति तत्र पारस्पर्यं विद्यते त्रिकोणगतिरिति तस्य नाम तत्त्वज्ञानेन भक्तिः भक्त्या गुरुप्राप्तिः एवं गुरुणा तत्र गुरुणा दत्तं तत्त्वज्ञानं गुरुप्रसादिततत्त्वज्ञानेन निरवधिकभक्तिप्राप्तिः इति तत्र कुत्रचित् सम्प्राप्य कुत्रचित् सम्प्राप्य तद्वारा इतरेषां साधनानां प्राप्तिः क्रमशः अस्माभिः स्वीकर्तुं शक्यते इति तत्र विषयः अत एव तत्त्वज्ञानं विना यदि अनुदितः संशय विपर्यय अर्थात् अज्ञान अन्यथा ज्ञान विपरीतज्ञान येषां पूर्वजन्मपुण्यद्वारा संस्कारद्वारा शुचीनां श्रीमतां गेहे केचन अभिजायन्ते तादृशानां विषये पूर्वपुण्यबलेन ईषद्बलेन ते सुसंस्कृताः भवेयुः तादृशानां विषये किञ्चित् तत्र भक्तिज्ञानादिकं विद्यते एव परन्तु समग्रतया अविच्छिन्नतया तत् प्राप्तव्यं चेत् अज्ञान अन्यताज्ञानविपरीतज्ञानानां खण्डनं तत्र आवश्यकं भवति ज्ञानसाधनेनैव तस्य खण्डनं भवति येन द्वारेण निःसंशयात्मकज्ञानं भवति भगवति परिपूर्णप्रेम भगवदनुभूतिविषयेपि निष्प्रत्यूहतया अस्माभिः अनुभोक्तुं शक्यते अत एव तत्त्वज्ञानं विना या भक्तिं कुर्यात् तादृशस्य भक्तिः खण्डिता विच्छिन्नयुक्ता भवेत् इति शास्त्रवर्याणाम् अभिप्रायः अत एव तत्त्वज्ञानं विना भक्तिरपि न भाति यदि गुरुर्विद्यते गुरोः अनुग्रहस्य फलनायपि अस्माकं तत्त्वज्ञान अनुष्ठानादयः तत्र अपेक्षन्ते इति यथा पक्षद्विकं विद्यते पतङ्गस्य तद्वत् ज्ञान अनुष्ठानं विना सद्गुरुं प्राप्योऽपि सा विनष्टो भवेत् भक्तिं प्राप्योऽपि स तु विलीनो भवेत् सद्गुरुं प्राप्योऽपि स विनष्टो भवेत् अत एव तत्त्वज्ञानस्य आवश्यकता विद्यते शास्त्रेषु उक्तं तं तं नियमो आस्थाय प्रकृत्या नियता स्वय इति भगवद्गीतासु साक्षात् भगवता श्रीगीताचार्येण उक्तं देवताभक्तिविषये सात्विका राजसा तामसा इति आचार्यवर्यैः अधुना कथितम् एवं सात्विकबुद्धिग्रस्ताः तेषां भोजन भजन पूजन अनुष्ठान सहवास मिलन सङ्कलन तेषां बुद्धि दीक्षा प्रयोग प्रचार प्रवृत्तिविषयेषु तत्र सत्त्वग्रस्ताः सत्त्वगुणसम्पन्नाः सात्विकमार्गे ते गच्छेयुः तमप्रवृत्ताः मध्ये एव तिष्ठन्ति अधो गच्छन्ति तामसः इति तस्मिन्नेव गीताशास्त्रे कथितं किल एवं न तु केवलदेवतात्मकविषये तत्त्वज्ञानविषयेपि प्रवेशः